हरिः ॐ। ॐ भूः ॐ भुवः ॐ स्वः। नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिसन्ता विचाकशीः जामिकुं गिरिसन्तहस्ते बिभ्रक्यास्तवे शिवां गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वां गिरिसाक्षाद्वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अद्य वोचदधिवक्ता प्रथमो देव्यो विखक महेश सर्वान् जम्भयन्स सर्वांश्च जातु धान्यो धराचीः परासुव असोजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे जैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुं हेड ईमहे अयोजो वषर्पति नीलग्रीवो विलोहितः उतैनन् गोपा अदृशन्नदृशन्नुदार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयोरात्न्योज्याम जाश्च ते हस्त इखवः पराता भगवो वप विज्यं धनुः कपद्दिनो विशल्यो बाणवा उत अरेषन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मिडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वयमक्षमया परिभुज परिते धन्वनो हेतिरस्मान् विणक्तु विश्वतः। अथो ज इकुदिस्वारे अस्मिन्निदेहितम् अवतत्यधनुष्टपगुं सहस्राक्षसते कुदे निषिर्ज शल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायानान्तताय धृष्णवे मुभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानु अर्भकं मान उक्षन्तमुत मान उक्षितं मानवधिः पितरं मोतमातरं मानः प्रियास्तन्व रुद्ररीरिखः मानो तनये मान आयुकिमानो गोकुमानो अश्वे कुरीरिखः मानोभिरानुद्रवामिनो वधीर अविग्मन्तः सदमित्वा हवामहे। बाहवे सेनाने दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सगविञ्जराय त्विहीमते पथीनां पतये नमो नमो हरिकेशायोपवेदिने पुष्टानां पतये नमो नमः। बभ्लुताय व्याधिने नानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः। श्रुताय हन्त्यै वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवृष्कृतायोषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः। ऊचे। गोखाय क्रन्दयति पत्तीनां पतये नमो नमः। कृत्स्नाय तया धावते सत्त्वानां पतये नमो नमः। समानाय निव्याधिन आव्याधिनीनां पतये नमो नमो। निगङ्गिण इगुधिमते तस्कराणां पतये नमो नमः। निजेरवे परिचरायारण्यानां पतये नमो नमो। वञ्चते परिवञ्चते सायूनां पतये नमो नमो। निगङ्गण पतये नमो नमः। सिगागुं सद्भ्यो मुष्णतां पतये नमो नमः। सिमभ्यो नतञ्चरद्भ्यो भ्यो विकृन्तानां पतये नमः। गिणे गिरिचराय कुलुञ्चानां पतये नमो नमः। इगुक्रद्भ्यो मद्भ्यश्च वो नमो नमो। आतन्वानेभ्यः प्रतिदधानेभ्यश्च भ्यश्च वो नमो नमः। आयच्छद्भ्यो स्यद्भ्यश्च वो नमो नमो। विषयद्भ्यो विवदभ्यश्च वो नमो नमः। स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः। शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमो। स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः। आव्याधिनीभ्यो विभजन्तिभ्यश्च वो नमो नमः। उगणाभ्यः स्त्रीगुं हतिभ्यश्च वो नमो नमो। गणेभ्यो गणपतिभ्यश्च वो नमो नमो। भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो। गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो। विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमो। रथेभ्यो अरथेभ्यश्च वो नमो नमः। क्षत्रिभ्यः सगृहीतृभ्यश्च वो नमो नमो। महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षेभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो। निगादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः। स्वनेभ्यो मृगयुभ्यश्च वो नमो नमः। स्वभ्यः स्वपतिभ्यश्च वो नमो नमो। भवाय च रुद्राय च नमः। सर्वाय च पशुपतये च नमो। नीलग्रीवाय च शितिकण्ठाय च नमः। कवर्दिने च विप्रकेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो। गिरिशयाय च शिविवेष्ठाय च नमो। मेढुष्टमाय च कुमते च नमो। ह्रस्वाय च वामनाय च नमो। बृहते च वर्गीयसे च नमो। वृद्धाय च सवृद्धे च नमो। उग्रयाय च प्रथमाय च नमः। आसवे च जुराय च नमः। शीघ्राय च शिव्याय च नमः। ऊर्म्याय च वशन्याय च नमो। नादेयाय च दीप्याय च ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च परजाय च नमो। मध्यमाय च गल्पाय च नमो। जज्ञाय च बुध्न्याय च नमः। शोभ्याय च प्रतिसर्ज्याय च नमो। ज्याम्याय च क्षेम्याय च नमः। श्लोक्याय च वशन्याय च नमः। ऊर्वजाय च कल्याय च नमो। वन्याय च कक्ष्याय च नमः। ऊर्वाय च प्रतिस्रवाय च नमः। आसुखेणाय च सुरथाय च नमः। शूराय च वभेदिने च नमो। बिल्विने च कवर्चिने च नमो। वर्मिणे च वरूथिने च नमः। श्रुताय च श्रुतसेनाय च नमो। दुन्दुभ्याय च हनन्याय च नमो। धृष्णवे च प्रमिषाय च नमो। निखङ्गिणे च बुद्धिमते च नमस्ते तीक्ष्णे चायुधिने च नमः। स्वायुधाय च सुधन्वने च नमः। श्रुत्याय च पत्याय च नमः। काट्याय च नीप्याय च नमः। कुल्याय च सरस्याय च नमो। नाधेयाय च वैशन्ताय च नमः। कूप्याय च भट्याय च नमो। विद्याय च तप्याय च नमो। विज्ञाय च विद्युत्याय च नमो। वक्ष्याय च वक्ष्याय च नमो। वात्याय च यज्ञाय च नमो। वास्तव्याय च वास्तुपाय च नमः। सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः। संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः सम्भवाय च मयभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ज्याय च वाज्याय च नमः प्रतरणाय चोतरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शरप्याय च फेन्याय च नमः शिगत्याय च प्रभज्याय च नमः कीगंशिलाय च क्षयणाय च नमः प्रवर्धिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो वज्राय च गोष्ठ्याय च नमस्तल्प्याय च गिर्जाय च नमो हृदज्याय च निवेख्याय च नमः काट्याय च गभ्रेष्ठाय च नमः श्रुत्याय च हरित्याय च नमः पागुं सव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शूर्व्याय च नमः परणाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रपिदते च नमः विगुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनीरे हतेभ्यः अपि अन्धसस्पते दरिद्रनीललोहिता आसां प्रजानामेकां पशूनां मा भेर्मारोङ्गमोचनः किञ्चनाम मत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा शमसद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखरि शिवा ऋतस्य भेखरि तया नो मृडजीवसि परिणो रुद्रस्य हेतिर्वृणक्तु परिदेहसुमतिर्वजिरायुः अवस्थिरामभवभ्यस्तनु कायतनयाय मृड मृडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचरपिन कं बिभ्रदागहि विगिरीन्द्र विलोहितन्नमसे अस्तु भगवः जाते सहस्रगुं हेतयो न निवपन्तु ताः सहस्राणि सहस्रशो बहवो सवहेतयः तासामिशानो भगवः पराचीना मुखाकृति संख्याता सहस्राणि जे रुद्रा अधिभूम्याम ते कागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महन्त्यर्णवे अन्तरिक्षे भव अधि ते कागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसृताः ते कागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते कागुं सहस्रयोजने वधन्वानि तन्मसि जय वृक्षे कुशकपिञ्जरा नीलग्रीवा विलोहिताः ते कागुं सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते कागुं सहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्जुदः ते कागुं सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिणाः ते कागुं सहस्रयोजने वधन्वानि तन्मसि जेनेकु विभजन्ति पात्रे कुपिबतो जनान् ते कागुं सहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुं सहस्र दिशो रुद्रावितशिरे ते कागुं सहस्रयोजने वधन्वानि तन्मसि सुरुद्रेभ्यो जे दिवि ते खां वखमिखवः। तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचे दशोदीचे दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्धुक्मो जश्चनो द्वेष्टितमेखा जम्भे दद्मः। नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेखां वात इखवः। तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोदीचे दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्धुक्मो जश्चनो द्वेष्टितमेखां जम्भे दद्मः। नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिकवः। तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोदीचे दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्धुक्मो जश्चनो द्वेष्टितमेखां जम्भे दद्मः। हरिः ॐ। ॐ स्वाहा ॐ भुवः ॐ भूः।